सूर्यमण्डलसंस्थिताय नमः। श्रीपथते नमः। ॐ भूमिचारणे नमः। ॐ विमलाध्यभिसंवृताय नमः। जगत्कुटुम्बचरित्रे नमः। रक्षकाय नमः। ॐ कामितप्रदाय नमः। अवस्थात्रयजन्त्रे नमः। बलवीरतुङ्गस्तने नमः। ॐ सुरक्तपद्मपत्राभ करपादतलाजे नमः। ॐ सुमाधे नमः। सुरत्राङ्गरकेयूरकाञ्चीनोपरशोभितारे नमः। यक्षगर्तमसंलिग्ध सर्वाङ्गारे नमः। ॐ चरणं पवित्रं विततं पुराणं तेन भूतस्तरदुष्कृतानि तेन पवित्रेण शुद्धेन भूताः अतिभापनमराधन्तरेव। सर्वस्तनोतिरात्रमुत्तममहद्भवति सर्वस्याप्ति सर्वस्तचित्ति सर्वमेव तेनाप्नोति सर्वं जगति। प्रियार नमः। राकेन्दु सङ्कासनकार नमः। कोमलाङ्घ्रिसररकाय नमः। कच्छपप्रभदार नमः। नित्यकर्मपरारणार नमः। ॐ दर्शिता व्यक्तरूपार नमः। वीणानाद प्रमोदितार नमः। षट्कोटितीर्थचर्यापते नमः। देवतीर्थकृतास्तवाद नमः। ॐ बिल्वामलजलस्राजने नमः। सरस्वत्यम्बुसेवितार नमः। तुम्बुरुदक संस्पर्शजरचित्तरमोपकार नमः। नमः। ॐ महावीराय नमः। महातुष्टाय नमः। महापुष्टाय नमः। महागुणाय नमः। महादेवाय नमः। महाबाहवे नमः। महाधर्माय नमः। महेश्वराय नमः। समीपगाय नमः। दुरगामिने नमः। स्वर्गमार्गनिरर्गणाय नमः। नघाय नमः। नगधराय नमः। नगाय नमः। नागेशाय नमः। नागपालकाय नमः। हिरण्मदाय नमः। स्वर्णरेतसे नमः। हिरण्याक्षिणे नमः। हिरण्यदाय नमः। गुणकन्याय नमः। ॐ शरण्याय नमः। पुण्यकीर्तने नमः। पुराणकाय नमः। जन्यभृते नमः। जनसान्धत्ताय नमः। दिव्यपञ्चायुधाय नमः। वासिने नमः। दौर्जन्यभङ्गाय नमः। पर्जन्याय नमः। सौजन्यधराय नमः। आलजाय नमः। जलं तरं तकाय नमः। भस्मदैत्यनाशिने नमः। महामनसे नमः। ॐ श्रेष्ठाय नमः।